नीलाद्रौ शङ्खमध्ये शतदलकमले रत्नसिंहासनस्थं सर्वालङ्कारयुक्तं नवघनरुचिरं संयुतं चाग्रजेन भद्रायाः वामभागे रथचरणजूतं ब्रह्मरुद्रेन्द्रवन्द्यं वेदानां सारमीशं स्वजनपरिवृतं ब्रह्मदारु स्मरामि ब्रह्मदारु स्मरामि ब्रह्मदारु स्मरामि। चतुर्भुजो जगन्नाथ कंठशोभितकौस्तुभः पद्मनाभो देवगर्भश्चन्द्रसूर्यविलोकनः जगन्नाथो लोकनाथो नीलाद्रीशः परोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः। कम्बुपाणिः चक्रपाणिः पद्मनाभो नरोत्तमः जगतां पालको व्यापी सर्वव्यापी सुरेश्वरः लोकराजो देवराजः शक्रो भूपस्य भूपतिः नीलाद्रिपातिनाथश्च अनन्तः पुरुषोत्तमः। तार्क्ष्योऽध्यायः कल्पतरुः विमला प्रीतिवर्धनः बलभद्रो वासुदेवो माधवो मधुसूदनः दैत्यारिः पुण्डरीकाक्षो वनमाली बलप्रियः ब्रह्मा विष्णु वृष्णिवंशो मुरारिः कृष्णकेशवः। श्रीरामः सच्चिदानन्दो गोविन्दः परमेश्वरः विष्णुर्जिष्णुर्महाविष्णुर्प्रभविष्णुर्महेश्वरः लोककर्ता जगन्नाथो महीकर्ता महाजशः महर्षिः कपिलाचार्यो लोकचारी सुरोहरिः। जीवपालश्च शूरः संसारपालकः एको
चतुर्बाहुः शतबाहुः सहस्रकाः पद्मपत्र विशालाक्षः पद्मगर्भ परो हरिः पद्महस्तो देवपालो दैत्यारी दैत्यनाशनः चतुर्मूर्तिश्चतुर्बाहुश्चतुराननसेवितः पद्महस्तश्चक्रपाणिः शङ्खहस्तो गदाधरः महावैकुण्ठवासी च लक्ष्मीप्रीतिकरः सदा विश्वनाथः प्रीतिदश्च सर्वदेवा प्रियङ्करः विश्वव्यापी दारुरूपश्चन्द्रसूर्यविलोचनः गुप्तगङ्गोपलब्धिश्च तुलसी प्रीतिवर्धनः जगदीशः श्रीनिवासः श्रीपतिः श्रीगदाग्रजः सरस्वती मूलाधारः श्रीवत्सः श्रीदयानिधिः प्रजापतिः भृगुपति भार्गवो नीलसुन्दरः जोगमाया गुणारूपो जगज्जोनीश्वरो हरिः आदित्यः प्राणयोद्धारी आदौ संसारपालकः कृपाविष्टः पद्मपाणि रमूर्तिर्जगदाश्रयः पद्मनाभो निराकारः निर्लिप्तः पुरुषोत्तमः कृपाकारः जगद्व्यापी श्रीकरः शङ्खशोभितः समुद्रकोटिगम्भीरो देवता प्रीतिदः सदा सुरपतिर्भूतपतिर्ब्रह्मचारी पुरन्दरः आकाशो वायुमूर्तिश्च ब्रह्ममूर्तिर्जलस्थितः ब्रह्मविष्णुदृष्टिपालः परमोऽमृतदायकः परमानन्दसम्पूर्णः पुण्यदेहः परायणः धनी च धनदाता च धनगर्भो महेश्वरः पाशपाणिः सर्वजीवः सर्वसंसाररक्षकः देवकर्ता ब्रह्मकर्ता वसिष्ठो ब्रह्मपालकः जगत्पतिः सुराचार्यो जगद्व्यापी जितेन्द्रियः महामूर्तिर्विश्वमूर्तिर्महाबुद्धिपराक्रमः सर्वबीजार्थचारी च द्रष्टवेदपतिः सदा सर्वजीवस्य जीवश्च गोपतिर्मरुताङ्पतिः मनोबुद्धिरहङ्कार कामाद्रिक्रोधना
विश्वकर्मा बड़ो बड़ा। अनेक मूर्ति सततं सत्यवादी सतंगति लोक ब्रह्मा बृहद ब्रह्मा स्थूल ब्रह्मा सुरेश्वरः जगद्व्यापी सदाचारी सर्वभूतस्य भूपतिः दुर्गपालः क्षेत्रनाथो रतीशो रतिनायकः। परमः परपालकः अकारादिमकारान्तो मध्योकारः स्वरूपधृक् स्तुतिस्थायी स्वमपाश्च स्वाहाकारः स्वधकारः। मत्स्यकूर्मो वराहश्च नरसिंहश्च वामनः परशुरामो महावीर्यो रामो दशरथात्मजः देवकीनन्दनः श्रेष्ठो नृहरिः नरपालकः वनमाली देहधारी पद्ममाली विभूषणः। जातिजूति प्रियः सदा बृहत्पिता महापिता ब्राह्मणो ब्राह्मणप्रियः कल्पराजः खगपतिर्देवेशो देववल्लभः परमात्मा बड़ो राज्ञं माङ्गल्यं सर्वमङ्गलम्। सर्वबलो देहधारी राज्ञं च बलदायकः नानापक्षी पतङ्गानां पावनो परिपालकः वृन्दावन विहारी च नित्यस्थलविहारकः क्षेत्रपालो मानवश्च भुवनो भवपालकः। सत्वं रजस्तमो बुद्धिरहंकार परोपिता आकाशंगः रविः सोमो धरित्री धरणीधरः निश्चिन्तो योगनिद्रश्च कृपालुः देहधारकः सहस्रशीर्षा श्रीविष्णुर्नित्यो जिष्णुर्निरलयः। सत्यदीक्षादिपालकः कमलाक्षः स्वयंभूतः कृष्णवर्णो वनप्रियः कल्पद्रुमः पादपारिः कल्पकारी स्वयं हरिः देवानां च गुरुः सर्व देवरूपो नमस्कृतः।
जगद्वन्द्यः परोजमाः भूतवासी परोक्षश्च सर्ववासी चराश्रयः भागीरथी मनोबुद्धिर्भव मृत्युः परिस्थिताः संसार प्राणैः प्रीतः संसार रक्षः सदा नानावर्णधरो देवो नानापुष्पविभूषणः नन्दध्वजो ब्रह्मरूपो गिरिवासी गणाधिपः श्रीधरो हरिः महाज्योतिर्महावीर्यो बलवांश्च बलोद्भवः भूतकृद्भवनो देवो ब्रह्मचारी सुराधिपः सरस्वती सुराचार्यः सुरदेवः सुरेश्वरः अष्टमूर्तिधरो रुद्र इच्छामूर्तिः पराक्रमः महानागपतिश्चैव पुण्यकर्मा तपश्चरः दीनपो दीनपालश्च दिव्यसिंहो दिवाकरः अनाभोक्ता सभोक्ता च अविर्भोक्ता परोपरः मंत्रदो ज्ञानदाता च सर्वदाता परो हरिः परर्धिः परधर्मा च सर्वधर्मा नमस्कृताः क्षमादश्च दयादश्च सत्यदः सत्यपालकः कंसरिः केशिनाशी च नाशनो दुष्टनाशनः प्रीतिदश्चैव परमाः परपालकः जगद्धाता जगत्कर्ता गोपगोवत्सपालकः सनातनो महाब्रह्म फलदः कर्मचारिणां परमः परमानन्दः परर्धि परमेश्वरः शरणः सर्वलोकानां सर्वशास्त्र परिग्रहः धर्मकृतिर्महाधर्म धर्मात्मा धर्मबान्धवः मनः कर्ता महाबुद्धिर्महामहिमदायकः भूर्भुवस्व महामूर्तिः भीमो भीमा पराक्रमः पत्यभूतात्मको देवः पत्यमूर्तिः परात्परः विश्वकारो विश्वगर्वः सुरोहा च सुरेश्वर